श्री एकदंत गणेश स्तोत्रम्। मदासुरं सुशान्तं वै दृष्ट्वा विष्णुमुखासुरा भृगवादयस्य मुनय एकदन्तं समाययुः। प्रणम्य तं प्रपूज्यादौ पुनस्तं नेमुरादरात्। तुष्टुबुर्हर्षसंयुक्ता एकदन्तं गणेश्वरं देवर्षय ऊचुः। सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्तबोधम्। अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं ह्यवेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपा रचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समार्थभूता माया तया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं सेवन्तयापुस्तमजं त्रिसंस्था तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद्वै आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया त्रवेव सम्भूतमाद्यं तमसा विभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकशास्त्रं सत्त्वात्मकं शीतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेशं संसिद्धिरूपं विविधं बभूव सदैकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः। सम्प्रेरितं तच्च त्वया हरिस्थं तथा सुसृष्टं जगदंशरूपं तेनैव जानग्र्यमयमप्रमेयं तमेकदन्तं शरणं व्रजामः। जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदेव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः। एवं च सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाः सर्वे नक्षत्ररूपाणि विभान्ति खे वै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। तदाज्ञया देवगणो दिविस्थो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणो चलो वै
तमेकदन्तं शरणं व्रजामः तदाज्ञया शेष इलाधरो वै यदाज्ञया मोहप्रदस्य कामः यदाज्ञया कालधरुर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठराधिसंस्थः यदाज्ञया वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदयबोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। गृत्समत्वाच एवं स्थित्वा च प्रह्लादः देवासमुनयस्य वै तूष्णीं भावं प्रवद्येव नानृतुर्हर्षसंयुता शतानुवाच प्रीतात्मा एकदन्तः स्तवेन वै जगादतान् महाभागान् देवर्षीन् भक्तवत्सलः एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुरासहर्षिगणाखिला वृणध्वं वरदोऽहं वो दास्यामि मनेप्सितं भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं लभते धनधान्यकं गजस्वादिकमद्यन्तं राजभोगं लभेत् ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं च श्लोकाश्चैवैकविंशतिं पठति नित्यमेवं च दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा प्रहृष्टा देवतर्षयः ऊचुः करपुटाः सर्वे भक्तियुक्ता गजाननम्। श्रीगणेशस्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद् गणपतिस्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत्
तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्री गणेश दुर्ग स्तोत्रम्। श्रीकृष्ण उवाच वद शिव महानाथ पार्वती रमणेश्वर दैत्य संग्राम वेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत्। गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरवध वेलायां स्मरणीयं कमीश्वर। दिव्य दुर्ग प्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं। संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वती सुतः। प्रतीच्यां वक्रतुण्डस्य वायव्यां वरदप्रभुः। गणेशः पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षे धूम्रवर्णो ह्यधस्तात्पापनाशनः। एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृतं पापम् एकावृत्तेन नश्यते। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत्। मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते च भक्तितः। राज्यदानि सहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः। शाकनी डाकनी भूता प्रेतवेतालराक्षसा ब्रह्मराक्षसकूष्माण्डा प्रणश्यन्ति न दूरतः। प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिव्यदानि शतानि च। गजदानसहस्रं च गणेशस्तवनात् फलम्। श्रीवक्रतुण्ड गणेश कवचम्। मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः। त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति। हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः। जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः। स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ। करो परशुभृत् पातु हृदयं स्कन्दपूर्वजः। मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः। जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत्। जानुनी जगतां नाथो जङ्घे मूषकवाहनः। पादो पद्मासनः पातु पादाधूदैत्यदर्पः। एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः। पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः।
वज्रतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज्य विघ्नपां राजा राजसुतो राजा पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान समृद्धिः स्यात् तस्य नास्त्यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्रः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिद्वष्टा द्रव्यं पयोधृतं यं यं कामभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेद्द्रव्याहतैश्वर्यः स गणेशप्रसाद। श्री एकदन्त गणेश स्तोत्रम्। मदासुरं सुशान्तं वै दृष्ट्वा विष्णुमुखासुरा भृगवादयस्य मुनय एकदन्तं समाययुः प्रणम्य तं प्रपूज्यादौ पुनस्तं नेमुरादरात् तुष्टुबुर्हर्षसंयुक्ता एकदन्तं गणेश्वरं देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्तबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः अनन्तचिद्रूपमयं गणेशं ह्यवेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपा रचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं सेवन्तयापुस्तमजं त्रिसंस्था तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद्वै आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया त्रवेव सम्भूतमाद्यं तमसा विभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकशास्त्रं सत्त्वात्मकं शीतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेशं संसिद्धिरूपं विविधं बभूव सदैकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः सम्प्रेरितं तच्च त्वया हरिस्थं तथा सौसृष्टं जगदंशरूपं
तेनैव जानग्र्यमयमप्रमेयम् तमेकदन्तं शरणं व्रजामः जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदेव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः एवं च सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाः सर्वे नक्षत्ररूपाणि विभान्ति खे वै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरकोऽहरोऽपि तमेकदन्तं शरणं व्रजामः तदाज्ञया देवगणो दिविस्थो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणो चलो वै तमेकदन्तं शरणं व्रजामः तदाज्ञया शेष इलाधरो वै यदाज्ञया मोहप्रदस्य कामः यदाज्ञया कालधरुर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठराधिसंस्थः यदाज्ञया वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदयबोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः गृत्समत्युवाच एवं स्थित्वा च प्रह्लादः देवासमुनयस्य वै तूष्णीं भावं प्रवद्येव नानृतुर्हर्षसंयुता शतानुवाच प्रीतात्मा एकदन्तः स्तवेन वै जगादतान् महाभागान् देवर्षीन् भक्तवत्सलः एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुरासहर्षिगणाखिला वृणध्वं वरदोऽहं वो दास्यामि मनेप्सितं भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देह सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं लभते धनधान्यकं गजस्वादिकमद्यन्तं राजभोगं लभेत् ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं च श्लोकाश्चैवैकविंशतिं पठति नित्यमेवं च दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा प्रहिष्टा देवतर्षयः ऊचुः करपुटाः सर्वे भक्तियुक्ता गजाननम् श्रीगणेशस्तोत्रम् नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं
भक्तावासं स्मरे नित्यमायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद् गणपतिस्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीगणेशदुर्गस्तोत्रम्। श्रीकृष्ण उवाच वद शिवमहानाथ पार्वतीरमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवधवेलायां स्मरणीयं कमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं संग्रामे च शंसानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वती सुतः प्रतीच्यां वक्रतुण्डस्य वायव्यां वरदप्रभुः गणेशः पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षे धूम्रवर्णो ह्यधस्तात्पापनाशनः एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत्। मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते च भक्तितः। राज्यदानि सहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः। शाकनी डाकनी भूता प्रेतवेतालराक्षसा ब्रह्मराक्षसकूष्माण्डा प्रणश्यन्ति न दूरतः प्रणश्यन्ति च दूरतः। भूर्जेवा ताडपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिव्यदानि शतानि च। गजदानसहस्रं च
गणेशस्तवनात् फलम्। श्रीवक्रतुण्ड गणेश कवचम् मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः। त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति। हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः। जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः। स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ। करो परशुभृत् पातु हृदयं स्कन्दपूर्वजः। मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः। जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत्। जानुनी जगतां नाथो जङ्घे मूषकवाहनः। पादो पद्मासनः पातु पादाधो दैत्यदर्पः। एकदन्तोग्रतो पातः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः। पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः। वज्रतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः। चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत्। सिन्दूररक्तः कुसुमैर्दूर्वया पूज्य विघ्नपम्। राजा राजसुतो राजा पत्नी मन्त्री कुलं चलं। तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः। समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत्। धनधान समृद्धिः स्यात् तस्य नास्त्यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्रः। षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिद्वष्टा द्रव्यं पयोधृतं। यं यं कामभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेद्द्रव्याहतैश्वर्यः स गणेशप्रसाद। श्री एकदन्त गणेश स्तोत्रम्। मदासुरं सुशान्तं वै दृष्ट्वा विष्णुमुखासुरा भृगवादयस्य मुनय एकदन्तं समाययुः। प्रणम्य तं प्रपूज्यादौ पुनस्तं नेमुरादरात्। तुष्टुबुर्हर्षसंयुक्ता एकदन्तं गणेश्वरं देवर्षय ऊचुः। सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्तबोधम्। अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं ह्यवेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपा रचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं
सेवन्त आपुस्तमजं त्रिसंस्था तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद्वै आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया त्रवेव सम्भूतमाद्यं तमसा विभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकशास्त्रं सत्त्वात्मकं शीतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेशं संसिद्धिरूपं विविधं बभूव सदैकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः सम्प्रेरितं तच्च त्वया हृस्थं तथा सौसृष्टं जगदंशरूपं तेनैव जानग्र्यमयमप्रमेयं तमेकदन्तं शरणं व्रजामः जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदेव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः एवं च सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाः सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरकोऽहरोऽपि तमेकदन्तं शरणं व्रजामः तदाज्ञया देवगणो दिविस्थो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणो चलो वै तमेकदन्तं शरणं व्रजामः तदाज्ञया शेष इलाधरो वै यदाज्ञया मोहप्रदस्य कामः यदाज्ञया कालधरुर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठराधिसंस्थः यदाज्ञया वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदयबोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः गृत्समत्वाच एवं स्थित्वा च प्रह्लादः देवासमुनयस्य वै तूष्णीं भावं प्रपद्येव नानृतुर्हर्षसंयुता शतानुवाच प्रीतात्मा एकदन्तः स्तवेन वै जगादतान् महाभागान् देवर्षीन् भक्तवत्सलः एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुरासहर्षिगणाखिला वृणध्वं वरदोऽहं वो दास्यामि मनेप्सितं भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देह सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं
लभते धनधान्यकम् गजस्वादिकमद्यन्तं राजभोगं लभेत् ध्रुवम् भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकम् मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं च श्लोकाश्चैवैकविंशतिं पठति नित्यमेवं च दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा प्रहृष्टा देवतर्षयः ऊचुः करपुटाः सर्वे भक्तियुक्ता गजाननम् श्रीगणेशस्तोत्रम् नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीगणेशदुर्गस्तोत्रम् श्रीकृष्ण उवाच वद शिव महानाथ पार्वती रमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवधवेलायां स्मरणीयं कमीश्वर दिव्य दुर्ग प्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वती सुतः प्रतीच्यां वक्रतुण्डस्य वायव्यां वरद प्रभुः गणेशः पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षे धूम्रवर्णो ह्यधस्तात्पापनाशनः एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृतं पापम् एकावृत्तेन नश्यते गणेशाङ्गारशेषेण
दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते च भक्तितः राज्यदानि सहस्राणि तेषां फलमवाप्नुयात् कदाचित् पठ्यते भक्त्या हेरम्भस्य प्रसादतः शाकनी डाकनी भूता प्रेतवेतालराक्षसा ब्रह्मराक्षसकूष्माण्डा प्रणश्यन्ति न दूरतः प्रणश्यन्ति च दूरतः भूर्जेवा ताडपत्रे वा दुर्गं हेरम्बमालिखेत् करमूले धृतं येन करस्था सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिव्यदानि शतानि च गजदानसहस्रं च गणेशस्तवनात् फलम् श्रीवक्रतुण्ड गणेशकवचम् मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कंठं श्रीकण्ठवल्लभः स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ करो परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादो पद्मासनः पातु पादाधूदैत्यदर्पः एकदन्तोग्रतोपातः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः वज्रतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज्य विघ्नपं राजा राजसुतो राजा पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान समृद्धिः स्यात् तस्य नास्त्यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्रः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिद्वष्टा द्रव्यं पयोधृतं यं यं कामभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमाप्नोति वक्रतुण्डप्रसादतः भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेद्द्रव्याहतैश्वर्यः स गणेशप्रसाद। श्री एकदन्त गणेश स्तोत्रम् मदासुरं सुशान्तं वै दृष्ट्वा विष्णुमुखासुरा भृगवादयस्य मुनय एकदन्तं समाययुः प्रणम्य तं प्रपूज्यादौ पुनस्तं नेमुरादरात् तुष्टुबुर्हर्षसंयुक्ता एकदन्तं गणेश्वरं देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्तबोधं
अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः अनन्तचिद्रूपमयं गणेशं ह्यवेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपा रचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं सेवन्तयापुस्तमजं त्रिसंस्था तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद्वै आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया त्रवेव सम्भूतमाद्यं तमसा विभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकशास्त्रं सत्त्वात्मकं शीतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेशं संसिद्धिरूपं विविधं बभूव सदैकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः सम्प्रेरितं तच्च त्वया हरिस्थं तथा सुसृष्टं जगदंशरूपं तेनैव जानग्र्यमयमप्रमेयं तमेकदन्तं शरणं व्रजामः जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदेव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः एवं च सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाः सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरकोऽहरोऽपि तमेकदन्तं शरणं व्रजामः तदाज्ञया देवगणो दिविस्थो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणो चलो वै तमेकदन्तं शरणं व्रजामः तदाज्ञया शेष इलाधरो वै यदाज्ञया मोहप्रदस्य कामः यदाज्ञया कालधरुर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठराधिसंस्थः यदाज्ञया वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति
अनन्तरूपं हृदयबोधकं वै तमेकदन्तं शरणं व्रजामः। यं योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन स्तौति। अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। गृत्समत्युवाच एवं स्थित्वा च प्रह्लादः देवासमुनयस्य वै तूष्णीं भावं प्रपद्येव नानृतुर्हर्षसंयुता। शतानुवाच प्रीतात्मा एकदन्तः स्तवेन वै जगादतान् महाभागान् देवर्षीन् भक्तवत्सलः। एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुरासहर्षिगणाखिला वृणध्वं वरदोऽहं वो दास्यामि मनेप्सितं। भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देह सर्वसिद्धिप्रदायकं। यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्वं लभते धनधान्यकं गजस्वादिकमद्यन्तं राजभोगं लभेत् ध्रुवं। भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं। मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनता। एकविंशतिवारं च श्लोकाश्चैवैकविंशतिं पठति नित्यमेवं च दिनानि त्वेकविंशतिं। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत्। नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः। तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै। एवं तस्य वचः श्रुत्वा प्रहृष्टा देवतर्षयः ऊचुः करपुटाः सर्वे भक्तियुक्ता गजाननम्। श्रीगणेशस्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीगणेशदुर्गस्तोत्रम्। श्रीकृष्ण उवाच वद शिव महानाथ पार्वती रमणेश्वर दैत्यसंग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरवध वेलायां स्मरणीयं कमीश्वर
दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं। संग्रामे च शंसानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बः आग्नेयामग्नितेजसा यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वती सुतः। प्रतीच्यां वक्रतुण्डस्य वायव्यां वरदप्रभुः गणेशः पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षे धूम्रवर्णो ह्यधस्तात्पापनाशनः एवं दश दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृतं पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत्। मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते च भक्तितः। राज्यदानि सहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः। शाकनी डाकनी भूता प्रेतवेतालराक्षसा ब्रह्मराक्षसकूष्माण्डा प्रणश्यन्ति न दूरतः। प्रणश्यन्ति च दूरतः। भूर्जेवा ताडपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिव्यदानि शतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। श्रीवक्रतुण्ड गणेश कवचं मौलिं महेशपुत्रो व्यात्। भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे। शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु घ्राणं। मुखं पातु गजाननः जिह्वां पातु गणेशो मे। कण्ठं श्रीकण्ठवल्लभः स्कन्धो महाबलः पातु। विघ्नः पातु मे भुजौ करौ परशुभृत् पातु। हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु। नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः। शक्तिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः। पादो पद्मासनः पातु पादाधो दैत्यदर्पः। एकदन्तोग्रतो पातः एकदन्तोग्रतः पातु। पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः। वज्रतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः। चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत्। सिन्दूररक्तः कुसुमैर्दूर्वया पूज्य विघ्नपं। राजा राजसुतो राजा पत्नी मन्त्री कुलं चलं। तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः। समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत्। धनधान समृद्धिः स्यात्
तस्य नास्त्यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदेकाग्रः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिद्वष्टा द्रव्यं पयोधृतं यं यं कामभिध्यायन् कुरुते कर्म किंचन तं तं सर्वमाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेद्द्रव्याहतैश्वर्यः स गणेशप्रसादतः।